प्रत्यक्षयागत्य सेवां करोमि सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्वत्वं शेषशैलशिखामणे अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्वत्वं शेषशैलशिखामणे श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसाम् सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने त्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्त्यनुरूपाय वेङ्कटेशाय मङ्गलम् राजस्वचरणं पुंसां शरण्यत्वेन पाणिना विश्वं वेङ्कटेशाय मङ्गलम् दयामुदतरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् षड्भूषाम्बरहेदीनां सुषमावहमूर्तये सर्वार्थिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमयानममानाय वेङ्कटेशाय मङ्गलम् रमयानममानाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातुमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् कमलाकुचूचुककुङ्कुमतो नियता स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणागत वत्सलसारनिधे परिपालय मां वृषशैलपते अधिवेलतया तव दुर्विषहैरनुदैरकृतैरपराधशतैः
धरितं त्वदितं वृषशैलपात् परदेवतया गदितान्निगमैकमलादयितान्न परं कलये When your morning briefings are the perfect blend of clarity and calm. And by noon, किसने गाया है राम मेरी राधारानी का जिस